श्रीगुरुभ्यो नमः। अस्याघाभीर इव तोऽग्नेरीशितमर्त्याः तिग्मजम्भस्य मेल्भुषाः तमर्वन्तन्नसानसिमारुषन्नदिवशिषुम् मर्मृज्यन्ते दिवे दिवे बोधन्यन्माहरिभ्यां कुमारः साह देव्यः अच्छानहूत उदारम् उदत्याय जता हरि कुमाराः साह देव्यात् प्रयाता सद्य आदादे एष वान् देवावश्विना कुमारः साह देव्यः दीर्घायुरस्तु सोमाकः तय्यो वन्दे कुमारं साह देव्यं दीर्घायुषं कृणोतना कुमारं माता युवतिः समुद्धं गुहा विभर्ति न ददाति भित्रे अनेकमस्य न निरञ्जनासः पुरः पश्यन्ति निहितमरतो त्वमेतं त्वय्युवते कुमारं पेषी बिभर्षि महिषी जजान पूर्वीर्हि गर्भः शरदो भवर्धा पश्यन् जातं यदसूत माता हिरण्यदन्तं शुचिवर्णमाराक्षेत्रादपश्यमायुधाभिमानं दधानो अस्मात् अमृतो विब्रह्मत् किं मामानिन्द्राः कृणवन्नुक्ताः क्षेत्रादपश्यं सनुतश्चरन्तं सुमध्यूथन्न पुरुषोभमानं न ता अग्रभ्रन्न जानिष्टहिषः पलिग्निरुद्योगतयो भवन्ति मर्यकं वियवन्त गोभिर्नयेषां गोपा अरणश्चिदासा य ईं जगृभुरवते सृजन्त्वा जातिपश्व उपनश्चिकित्वा।